दशमस्कन्धः अथाष्टसप्ततितमोऽध्यायः 78th chapter रागं माण्डु। श्रीशुक उवाच शिशुबालस्य शाल्वस्य पौण्ड्रकस्यापि दुर्मतिः परलोकगतानां च कुर्वन् पारोक्ष्य सौहृदम् एकः पदाति संक्रुद्धः गदापाणिप्रकम्पयन् पद्भ्यामिमां महाराज महासत्त्वो व्यदृश्यत तं तदा यान्तमालोक्य गदामादाय सत्वरः अवप्लुत्य रथात् कृष्टः सिन्धुं वेलेव प्रत्यधात् कदामुद्यम्य कारुषो मुकुन्दं प्राह दुर्मदः दिष्ट्या दिष्ट्या भवानद्य मम दृष्टिपथं गतः त्वं मातुलेयो न कृष्ण मित्रद्रुमाजिगंससि अतस्त्वां गतया मत्त हनिष्ये वत्सकल्पया तर्ह्यानुज्ञमुपज्ञ मित्राणामित्रवत्सलः बन्धुरूपमनिमुहत्वा व्याधिं देहचरं यथा एवं वृक्षे स्तुतन्वाक्यैः कृष्णं तोत्रेणद्वीपम् गदया ताडयन्मूर्ध्ने सिंहमद्य न दक्षसः गदया विगतोऽप्याजौ न च चालयतु त्वगक कृष्णोऽपि तमहन् गुर्व्या कौमोदक्यास्तनान्तरे गदानल्पिन्न हृदय उद्गमन्मुखात् प्रसार्य केशबाह्वङ्ग्रीं धरण्यान्यपतद्यसुः ततस्तुक्ष्पदनं ज्योतिः कृष्णम् आवेशितदद्भुतम् पश्यतां सर्वभूतानां यथा चैद्यवदे नृप विदूरतस्तु तद्भ्राता भ्रातृशोकपरिप्लुतः आगच्छत् असि जन्मभ्यामुश्वसन् तज्जिगांसया तस्य चावदतः कृष्णः चक्रेण क्षुरणेमिना शिरोजहार राजेन्द्र सकिरीटं सकुण्डलम् एवं सर्वं शाल्वं च दन्तवक्त्रं समानुजम् हत्वा दुर्विषः अनन्यैः ईडितः सुरमानवैः मुनिभिः सिद्धगन्धर्वैः विद्याधरमहोरगैः अप्सरो विप्रतुगणैः यक्षे किन्नरचारणैः उपगीयमानं जयः कुसुमैरभिवर्षितः कृतश्च वृष्टिप्रवरैः विषे विवेशालङ्कृतः पुरीम् एवं योगेश्वर कृष्णः भगवान् जगदीश्वरः ईयते पशुदिष्टीनां निर्जितो जयतीति सः श्रुत्वा युद्धोद्यमं रामः कुरूणां सह पाण्डवैः तीर्थाभिषेकव्याजेन मध्यस्थः प्रेयो किल स्नात्वा प्रवासे सन्दप्य देवर्षि पितृमानवान् सरस्वतीं प्रतिश्रोदं ययो ब्राह्मणसंवृतः प्रतूदकं बिन्दुसरः त्रितकुम्भं सुदर्शनं विशालं ब्रह्मतीर्थं च चक्रं प्राचीं सरस्वतीं यमुनामनुयान्येव गङ्गामनुज भारत जगामनैमिषं यत्र ऋषयस्तत्र मासते तम्मागतमभिप्रेत्य मुनयो दीर्घसत्रिणः अभिनन्द्य यथा न्यायं प्रणम्य उत्थाय चार्चयन् सोर्चितः सपरिवारः कृतासनपरिग्रहक रोमहर्षणमासीनं महर्षे शिष्यमैक्षत अप्रत्युत्तायिनं सूतम् अकृतः ब्रह्मणाञ्जलिम् अध्यासीनं शतान् विप्रान् चुकोप उद्वीक्ष्य माधवः तस्मादसाविमान् विप्रान् अध्यास्ते प्रतिलोमजः धर्मपालान् तथैवास्मान् वदमर्हति दुर्मतिः ऋषेर्भगवतो भूत्वा शिष्योदीत्य बहूनि च स इतिहासपुराणानि धर्मशास्त्राणि सर्वशः अदान्तस्य विनीतस्य वृथा पण्डितमानिनः न गुणाय भवन्ति स्म नटस्येवाजितात्मनः एतदर्थो हि लोकेऽस्मिन् अवतारः कृतः वध्यामे धर्मध्वजी ध्वजिनस्ते हि पातकिनोऽधिकाः एतावदुक्त्वा भगवान् निवृत्तोऽसद्वधादपि भावित्वा तं क्षाग्रेण करस्तेनाहनत् प्रभुः आहा इति वादिनः सर्वे मुनयः खिन्नमानसाः ऊचुः सङ्कर्षणं देवम् अधर्मस्ते कृतः प्रभो अस्य ब्रह्मासनं दत्तम् अस्माभिः यदुनन्दन आयुः च आत्मा क्लमं तावद् यावत् सत्रं समाप्यते अजानतैवाचरितः त्वया ब्रह्मवदो यदा योगेश्वरस्य भवतो नाम्नायोऽपि नियामकः यद्येतत् ब्रह्मगत्यायाः पावनं लोकपावन चरिष्यति भवान् लोकसङ्ग्रहो अनन्यचोदितः श्रीभगवानुवाच करिष्ये वद निर्वेशं लोकानुग्रहकाम्यया नियमप्रथमे कल्पे यावान् सदुविधीयताम् दीर्घमायुः वधीरस्य सत्त्वम् इन्द्रियमेव च आशासितं यत्तद्ब्रूत साधये योगमायया श्रेय ऊचुः अस्तस्य वीर्यस्य
मृत्योः अस्माकमेव च यथा भवेत् वचः सत्यं तथा राम विधीयताम्। श्रीभगवानुवाच आत्मा वै पुत्र उत्पन्न इति वेदानुशासनम् तस्मादस्य भवेत् वक्ता आयुः इन्द्रियसत्त्ववान् किं वः कामो मुनिश्रेष्ठा ब्रूताहङ्करवाण्यत् अजानतस्त्वत्पचितिं यथा मे चिन्त्यतां बुधाः। ऋषय ऊचुः इल्वलस्य सुतो घोरो बल्वलो नाम दानवः तदूषयति न सत्रम् एत्य पर्वणि पर्वणि तब्बापं जगिदाशार्गदन्न शुश्रूषणं परम् भूय शोणितविन्मूत्र सुरामांसाभिवर्षिणम् ततश्च भारतं वर्षं परीत्य सुसमायुधः चरित्वा द्वादश मासान् तीर्थस्यायि विशुध्यसे इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे बलदेवचरिते बल्वलवधोपक्रमो नाम अष्टसप्ततितमोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द